द्वादश ज्योतिर्लिङ्गस्तोत्रम्। सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जयिन्यां महाकालम् ओङ्कारममरेश्वरम्। ॐ नमः शिवाय, ॐ नमः शिवाय। प्रज्वल्यां वैद्यनाथं च ढाकिन्यां भीमशङ्करं सेतुबन्धेतु रामेशं नागेशं दारुकावने। ॐ नमः शिवाय, ॐ नमः शिवाय। वाराणस्यान्तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं कृष्णेशं च शिवालये। ॐ नमः शिवाय, ॐ नमः शिवाय। एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठेत् नरः सप्तजन्मकृतं पापं स्मरणेन विनश्यति। सप्तजन्मकृतं पापं स्मरणेन